श्रीनाथादिगुरुत्रयं गणपतिं पीतत्रयं वैरकं सिद्धकं बटुकत्रयं पदयुगं द्रुतिक्रमं मण्डलं वीरान्वष्टचतुष्कषष्टिमुखं वीरावली पञ्चकं श्रीमनमालिनी मन्त्रिराजसहितं वन्दे गुरुमण्डलम्। सेवे सिन्दूरसन्दोहसुन्दरसाङ्गभासुरां करुणापूरपीयूखकटाक्षं करुणायिकां द्विनेत्रां दीवजं शान्तं गुरुं पद्मासनस्थितां योगपीठे समासीनं नमामि शिरसि स्थितां नमामि सद्गुरुं शान्तं प्रत्यक्षशिवरूपिणीं शिरोसा जगदविठस्थां मुक्तिकामार्थसिद्धये या नित्या परमाशक्तिर्जगच्चैतन्यरूपिणी तां नमामि महादेवी पञ्चमीं मातृरूपिणीं। यस्याः सर्वं समुत्पन्नं यस्यामद्यापि तिष्ठति ययमिष्यति तस्यां त्वां पञ्चमीं प्रणमाम्यहं। श्रीमत्कल्पतरोर्मूले भवन्या रत्नमन्दिरे रत्नसिंहासने देव्यः श्रीचक्रं प्रणमाम्यहं। भूगृहं गुणरेखाढ्यं वेदद्वारोपशोभितां त्रिवित्यं सुरसद्दलं तथाष्टद्दलकर्णिकां मनोकरं द्विकोणं वसुकोणं त्रिकोणकं मध्ये बिन्दुमहाचक्रं नित्यं श्रीत्रिपुरामयं ब्रह्माण्डाधारशक्तिश्च कलास्मरपुरन्दरः एताः संयोज्य पुरत ईश्वरीं योजयच्छिवे। चन्द्रबीजं बिन्दुसंस्थं शिवबीजं योजयेत् मदनं शत्रुबीजस्तां योजयेद्भुवनेश्वरीं। शिवबीजं मदानस्तां शत्रुषष्टिसमन्वितां तप्तमं तच्च शत्रुस्तं मायाबीजं समुद्धरेत्। तुङ्गास्खरं शिवादिस्तां मरुदिन्द्रसमन्वितां धराधरसुताबीजमेकत्रापि नियोजयेत्। बगलातुर्यो बीजाधः षोडशं च नियोजयेत्। वाकस्त्वां तुर्योकं बीजं शत्रुबीजं नियोजयेत्। पिनाकेशं चन्द्रसंस्थामाकाशामृतसंस्थितां चतुर्थस्वरसंयुक्तां नादबिन्दुसमन्वितां सर्वमेकत्र संयोज्य पञ्चपञ्चाक्षरी भवेत्। पञ्चकूटात्मिका विद्या सर्वतन्त्रेषु गोपिता। कलरीं कसकलरीं हकहलरीं हकलरीं हकलसरीं विद्याचूडामणिर्देवी प्रोक्त्या सर्वोत्तमोत्तमा। तव स्नेहान्मयाख्याता नाख्येया यस्य कस्यचित्। इन्द्रो मां रक्षयेत् प्राच्यामग्नेयामग्निदेवता। यां मे यमः सदा पातु नैऋते नैऋतिश्च मां पश्चिमे वरुणः पातु वायव्ये वायुदेवता। धनद्वच्चित्तरे पातु ऐशान्यामीश्वरोऽवतु। ऊर्ध्वं प्रजापतिः पाया दधाश्चानन्तदेवता। एवं दशो दिशे रक्षात् कुर्वन्त्वासाधिदेवताः। गणेशः सर्वदा पातु क्षेत्रे सुरक्षयेत् सदा। दारश्री सर्वदा पातु देहलीतादु सर्वदा। गणनाथः सदा पातु दुर्गा मां परिरक्षतु। बटुको भैरवश्चान्ते क्षेत्रपालो विरक्षतु। सह रत्न्या सपत्न्या च कामदेवश्च सर्वदा। प्रीत्या सह वसन्तोऽपि पातु मां नन्दने वने। चक्रश्च पश्चिमे द्वारे भवन्या रत्नमन्दिरे। शङ्खपद्मनिधिरक्षां कुरुतां कामसिद्धये। पातु मां रत्नसोपानां परमैश्वर्यशोभितं। रक्षयेत् पश्चिमद्वारे भवन्या रत्नमन्दिरे। सरस्वती महालक्ष्मीर्माया दुर्गा विभूतये। भद्रकाली तथा स्वस्ति स्वाहा चैव शुभङ्करी। गौरी च लोकधात्री च वागीश्वर्यादयो मम। एतश्चात्र स्थिताः सर्वा रक्षां कुर्वन्तु सर्वदा। पाषण्डाचारणो भूता भौमौ ये चान्तरिक्षगा। देवी लोके स्थिता च ते गच्छन्तु शिवगया। वस्तूनामाधिपो ब्रह्मा षष्ठा रक्षतु सर्वदा। कुलनाथः सदा पातु दीपनाथोऽपि सर्वदा। शिवं कुर्वन्तु तः सर्वा आसने पञ्चदेवताः। पृथ्वी त्वया धृता लोका देवी त्वं विष्णुना धृता। पञ्चमारे मां देवी पवित्रं कुरु चासनं। चक्रस्य दक्षिणे भागे श्रीमत्पात्रस्य मण्डले पञ्चरत्नानि मे पान्तु पूजकानां च सिद्धये। तत्र पत्रासने पुण्ये सर्वदा वह्निमण्डले मन्यश्च मण्डलं पातु कुलो देव्यास्य पूजने। धूम्रार्चिरुष्मज्वालिनी ज्वालिनी विस्फुलिङ्गिनी सुश्री स्वरूपा कपिला हव्यकव्यो वहेदसः। वह्नेर्दशकलाज्ञेयाः सर्वधर्मफलप्रदाः। एताभिः सहितो रक्षां कुर्याद्वैश्वानरो मम। तत्र पात्रो वरे दिव्ये श्रीमदादित्यमण्डले सूर्यस्य मण्डलं पातु मम सर्वार्थसिद्धये। तोपिनी तापिनी धूम्रा मरीचिर्ज्वालिनी रुचिः कुसुम्ना भोगधा विश्वा बोधिनी धोरिणी क्षमा कवाद्यर्णोयुताध्वानोष्ठदान्ता द्वादशोरिताः। एताः कलास्तु सूर्यस्य सूर्यमण्डलसंस्थिताः। एताभिः रक्षितौ रक्षामादित्यः प्रोकरोतु मे। तत्र पात्रमृते दिव्ये सोमस्यामृतमण्डले अमृतां सर्वदा पातु भैरवानन्दवेतुकाम्। अमृतामानदा पूषा तुष्टिपुष्टिरतिधृतिः। शशिनी चन्द्रिका कान्तिर्ज्योत्स्ना श्रीप्रीतिरङ्गदा पूर्णा पूर्णामृता कामोद्यायिन्या सरजः कला सोममण्डलमध्यस्था रक्षां कुर्वन्तु सर्वदा। रविवेदकलापूर्णे सुधा सम्पूर्णमण्डले नक्षत्राधिपति रक्षां करोतु मम भूतये। सूर्याग्निमण्डले दिव्ये सम्पूर्णे शशिमण्डले पातु मां खेचरी बीजं दोषैकादश नाशकृत्। शक्तियुक्ते सुरानन्दे भैरवाद्यैः सशक्तिभिः आनन्दभैरवो रक्षां करोतु मम सर्वदा। तत्र पूर्णामृते पुण्ये शक्तिर्यवारिणी कला आनन्दरूपिणी रक्षां करोतु मम सर्वदा। सृष्टिर्वृद्धिर्स्मृतिर्मेधा कान्तिर्लक्ष्मीर्द्युतिस्थिरा इति सिद्धिर्कृति ख्याता कथवर्गकलादश। अकार ब्रह्मणोत्पन्या सृष्टिकर्मणि तत्परा एताभिः सहितः पायाद् ब्रह्मा मां वाक्प्रदा सदा। जरा च पालिनी शान्तिरिक्षरी रतिकामके वरदालादिनी प्रीतिर्दीर्घा च तत्वर्गदाः। उद्धाराद्विष्णुसम्भूतः स्थितिकर्मणि तत्पराः एताभिः सहितः पायान् मां विष्णुः पुष्टिदायकः। तीक्ष्णा रौद्रीभया निद्रा तन्द्रीक्षुत्सोरोधिनी क्रिया उद्गारा मृत्युरूपा च वायवर्गकलादश। मकाराद्रुद्रसम्भूतः संसारनिरतः सदा एताभिः सहितो रुद्रो मां पायान् मृत्युनाशकः। तिरस्कारिण्यः पशुरीत पञ्चेन्द्रियविमोहनाः अनन्तान्तस्तत्त्वाः पञ्च पीता श्वेतारुणसिता। बिन्दोशिरा निन्दोरीश्वर सम्भूतः स्वरवर्गकलासता तिरोधानपराभिर्मां पायादेताभीश्वराः। निवृत्तश्च प्रतिष्ठा च विद्या शान्तिस्तथैव च इन्दिका दीपिका चेति रेचिका मोचिका परा सूक्ष्मा सूक्ष्मामृता ज्ञानामृता आप्यायनी तथा व्यापनी व्योमरूपा च अनन्ता चेति षोडश। एताः स्वरकलः नादात् सदाशिवसमुद्भवा अनुग्रहप्रदा नित्यं सर्वसिद्धिप्रदायिका एताभिः सहितः पायात् सदा पूर्वः सुवस्तुमां मातृका पातु मां नित्यं सर्वमन्त्रस्वरूपिणीम् अखण्डैकरसानन्दा करीमन्मण्डला सर्वदा पातु सर्वदा। अमृतेश्वरी सदा पातु दीपिका पातु सर्वदा मूलविद्या च मां पातु श्रीमत्त्रिपुरसुन्दरी कामेश्वर्यादिभिर्युक्ता नित्याभिः मां सदा। सर्वदा मण्डुकाकारे रुद्रः कालकनलो बभुः रक्षां करोतु ये नित्यां या मूलप्रकृतिः सदा। ततश्चाधारशक्तिर्या मम रक्षां करोतु सा। हनुमस्तु सततं पायादन्तो रक्षयेत् सदा। तस्य मूर्ध्नि स्थिता श्वेतवाराह परिरक्षतु दन्ते तस्य स्थिता पृथ्वी पातु नित्यं वसुन्धरा। समुद्रः सर्वदा पातु सुररत्नैर्वृतैः जलैः रत्नदीपं च मे रक्षां करोतु शरणपर्वतः। पातु मां नन्दनोद्यानं पान्तु मां कल्पभूरः। अधस्तेषां सदा पातु विचित्रा रत्नभूमिका बालुकाः मञ्चपां पान्तु पान्तु देवमहीरुहः। नवरत्नमया रस्रा प्राकार पान्तु मां नव। श्रीरत्नमन्दिरं दिव्यचिन्तामणिविभूषितां तत्र पद्मे महादिव्ये प्रभामण्डलवेदिका श्वेतछत्रं सदा पातु रत्नमुक्तामणिप्रभां प्रभामध्यस्थितं पातु रत्नसिंहासनं मां सिंहासनस्य पार्श्वस्थां धर्मो ज्ञानं च रक्षतु। वैराग्यं रक्षयन्नित्यमैश्वर्यं रक्षेत् सदा। अधर्मो रक्षयन्नित्यम् अज्ञानं परिरक्षतु। अवैराग्यां तु मां पायाद्वाणीश्वर्यं तु सर्वदा। सिंहासनस्य मध्यस्था दुर्गा मां परिरक्षतु। माया मां पातु तत्रैव विद्यां मां परिरक्षतु। वैराग्यं तु मां पायाद्वाणीश्वर्यं तु सर्वदा। सिंहासनस्य मध्यस्था दुर्गा मां परिरक्षतु। माया मां पातु तत्रैव विद्या मां परिरक्षतु। श्रीविद्या शुद्धविद्या च मातुङ्गी भुवनेश्वरी वाराही च समाख्यातः पञ्चविद्यस्य पान्तु माम्। अनन्तो रक्षयन्नित्यं फनपञ्चदशान्वितः तन्मध्यफनमध्यस्थां महापद्मं च रक्षतु। पातु चन्दनकन्दं मां ज्ञानानालं च सर्वदा। दला प्रकृतिरूपा मां प्रकृत्याकारकैसरैः पातु मां पातु नित्यं सा दत्तरूपा च कर्णिका। सूर्यस्य मण्डलं पातु पातु मां सोममण्डलं वन्यश्च मण्डलं पातु सत्त्वं रक्षतु सर्वदा। राजश्च पातु मां नित्यं पातु नित्यं तमो गुणः। आत्मा चैवान्तरात्मा च परामात्मा च रक्षतु। ज्ञानात्मा च तथा रक्षां करोतु मम सर्वदा। आत्मतत्त्वं शक्तितत्त्वं विद्वातत्त्वं तथैव च सदाशिवस्य यत्तत्त्वं तत्तत्सर्वं पातु मां सदा। ज्ञानं मया कला विद्या तत्त्वात्मानो विभूतयः रत्नसिंहासने देव्या रक्षां कुर्वन्तु सर्वदा। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः एते पञ्चमहाप्रेता रक्षां कुर्वन्तु सर्वदा। सुधारणावासनं पातु पातु पीताम्बुजासनं देव्यासनं पातु पातु चक्रासनं तु मां सर्वमन्त्रासनं पातु साध्यसिद्ध्यासनं तथा नवयोन्यासनं पातु सर्वदामरक्षणं करोतु कुलसुन्दर्यः कामरूपं शिवासनं तत्रैव संस्थितास्तेभ्ये रक्षां कुर्वन्तु सर्वदा। त्रिपुरा त्रिपुरेशी च त्रिपुराद्या च सुन्दरी त्रिपुरावासिनी पश्चात् त्रिपुराश्चिष्ट मालिनी सिद्धां भावैरवित्येतास्त्रिपुराद्याश्च पान्तु मां। गुरबोधिसिद्धौघो मानवौघ स्थिता स्थिता मुनिवेदनागसंस्था रक्षां कुर्वन्तु सर्वदा। समस्तप्रकटा गुप्ता सदा गुप्तश्चरा सता सम्प्रदायाः कुलत्तीर्णा निगर्भाश्च रहस्यकाः तथैवातिरहस्यश्च परापरहस्यकाः नवदा पूजनं तत्र योगिनीनां विधीयते। एतास्तु सततं रक्षां कुर्वतां योगिनीगणा त्रैलोक्यमोहनं चक्रं परिप्रथमं परिरक्षतु। अणिमा पश्चिमे पातु लघिमा चत्तरे तथा पूर्वद्वारे च महिमा ईशिता पातु दक्षिणे वशिता मारुते पातु प्राकाम्यतिशके तथा भुक्तिसिद्धिः सदा आग्नेया मिच्छा रक्षतु नैऋते। अधो पातु सदा प्राप्ति सर्वकामप्रदायिनी सर्वकामा सदा पातु ऊर्ध्वे चोर्ध्वनाशिनी। एतः परतमरेखायां सर्वा प्रकटपूरितः भैरवाश्चासिताङ्गो यः कामरूपस्य पीठके ब्रह्माणि सहितः पूर्वे द्वारे मां परिरक्षतु। मलये चक्रिदिग्भागे स्थिते रूढभैरवेः मायसी सहितः पातु कूलाचारस्य सिद्धये। चण्डः कोलगिरौ रक्षां कौमारी सहितो यमे करोतु भैरवो नित्यं भुजाकानां च सिद्धये। वैष्णवी सहिता क्रोधः कूलान्ते पीठराजके नैऋते सर्वदा पातु भोगमोक्षार्थसिद्धये। चौहार्ये पीठे पश्चिमे पीठे वाराही सहितः सदा उन्मत्तो भैरवो रक्षां करोतु मां सिद्धये। जालन्धरे महापीठे कपाली भैरवः सदा इन्द्राणि सहितो रक्षां वायव्ये प्रकरोतु मे। ओड्याने चोटरे पीठे चामुण्डा सहिता सदा विशोनो भैरवो पातु साधुकानां च सिद्धये। संहाराश्चण्डिकायुक्तो देवकाष्ठे च पीठके ऐशान्यां रक्षयेन्नित्यं कुलाचारस्य सिद्धये। एते द्वितीयरेखायां समष्टिताश्चतुर्श्रुताः गर्भसंशोभिनी मुद्रा पश्चिमे पातु सर्वदा द्राविणी चोत्तरे पातु पूर्वे चाकर्षणी सदा याम्ये वश्या सदा पातु उन्मादामारुते सदा इचे महाङ्कुशा पातु त्रिखण्ड पातु चानले नैऋते बीजमुद्रा च ऊर्ध्वे रक्षतु खेचुरी महामुद्रा तथा पातु जोगिनी जोगिनीरूपिणी सुसिद्धयोः मुद्रिकाश्च भैरवाः सहमातृकी एतश्चक्रासिता नित्यं सर्वकामफलप्रदा चतुरस्रे त्रिरेखासु रक्षां कुर्वन्तु सर्वदा। सर्वासा परिपूरकचक्रं द्वितीयं परिरक्षतु कामकर्षणरूपा च बुद्ध्याकर्षणरूपिणी अहङ्काराकर्षणी च शब्दाकर्षणरूपिणी शब्दाकर्षणरूपा च स्वरूपाकर्षणरूपिणी रसाकर्षणरूपा च गन्धाकर्षणरूपिणी चित्ताकर्षणरूपा च धैर्यकर्षणरूपिणी चित्ताकर्षणरूपा च नामाकर्षणरूपिणी बीजाकर्षणरूपा च आत्माकर्षणरूपिणी अमृताकर्षण देवी दशैराकर्षिणी तथा एतश्चक्रस्थिता नित्यं स्वरार्णा षोडशे दले सर्वाभीष्टप्रदा देव्यः रक्षां कुर्वन्तु सर्वदा। सर्वसंशोभनं चक्रं तृतीयं परिरक्षतु अनङ्गकुसुमा पूर्वे दक्षिणे रङ्गमेखला पश्चिमे रङ्गमदना उत्तरे मदनातुरा अनङ्गरेखा चाग्नेयां नैऋते अनङ्गवेगिनी वाते अनङ्गकुसा चैवे ईशे चनङ्गमालिनी कवर्गाद्यष्टवर्गस्था अष्टौ चानङ्गशक्तयः रक्षां कुर्वन्तु तः सर्वा देव्याश्चाष्टदले स्थिताः। सर्वसौभाग्यदं चक्रं चतुर्थं परिरक्षतु सर्वसंशोभिनी शक्तिः सर्वविद्राविणी तथा सर्वाकर्षणशक्तिश्च सर्वराधनस्वरूपिणी सर्वसम्मोहिनी शक्तिः सर्वस्तम्भनरूपिणी सर्वजिह्मनशक्तिश्च सर्वतोवस्वरूपिणी सर्वारञ्जनशक्तिश्च सर्वोन्मादस्वरूपिणी सर्वार्थसाधिनी शक्तिः सर्वसम्पत्तिपूरिणी सर्वमन्त्रिमयी शक्तिः सर्वदण्डशङ्करी चतुर्दशारचक्रस्था रक्षां कुर्वन्तु सर्वदा। सर्वार्थसाधकं चक्रं पञ्चमं परिरक्षतु सर्वसिद्धिप्रदा देवी सर्वसम्पत्प्रदायिनी सर्वप्रियङ्करी शक्तिः सर्वमङ्गलकारिणी सर्वकामप्रदा देवी सर्वसुखविमोचिनी सर्वमृत्युपशमनी सर्वविघ्ननिवारिणी सर्वाङ्गसुन्दरी देवी सर्वसौभाग्यदायिनी भैरदशारचक्रस्था रक्षां कुर्वन्तु सर्वदा। सर्वरक्षां करं चक्रं षष्ठं रक्षतु सर्वदा। सर्वज्ञा सर्वशक्तिश्च सर्वैश्वर्यफलप्रदा सर्वज्ञानमयी देवी सर्वव्याधिविनाशिनी सर्वोद्धारा स्वरूपा सर्वस्वापहरा तथा सर्वानन्दमयी देवी सर्वरक्षास्वरूपिणी तथैपीहे। अतैव हि महादेवी सर्वेप्सितफलप्रदा अन्तर्सारचक्रस्था रक्षां कुर्वन्तु सर्वदा। सर्वरोगहरं चक्रं सप्तमं परिरक्षतु। वाग्देवी वसिनी पातु पातु कामेश्वरी च मां। मोदिनी विमला पातु अरुणा जयिनी च मां। सर्वेश्वरी च मेजाक्षां रकुरुटां कौलिनी तथा वाग्देव्यः वरदा सन्तु सर्वे तुष्यन्तु पूजिताः। अष्टकोणान्तरे मान्ये रक्षां कुर्वन्तु सर्वदा। सर्वसिद्धिप्रदं चक्रमष्टमं परिरक्षतु। अष्टकोणान्तरस्थाने त्रिकोणे वैरोध्या श्रीमत्पाशाङ्कुशा धनुर्बाणाश्चायुधदेवताः सरङ्गदेवताः पान्तु अङ्गस्थाश्चाङ्गदेवता महादेव्याश्चक्रसंस्था रक्षां कुर्वन्तु सर्वदा। श्रीमत्त्रिकोणकोणगे मध्ये तु तत्र कोणत्रयेषु च मध्ये च सर्वदा पान्तु चतस्रः पीठदेवता। कामे कामेश्वरी पातु पूर्णे वज्रेश्वरी तथा जालन्धरे महापीठे मां तु भगमालिनी ओड्यानके महापीठे महात्रिपुरसुन्दरी सर्वानन्दमयं चक्रं नवमं परिरक्षतु। ऊर्जेन्दुभगनिपीठे तु बिन्दुचक्रनिवासिनी ब्रह्मस्वरूपिणी पातु श्रीमत्त्रिपुरसुन्दरी। योनिमध्ये तु परितो नित्या षोडशशक्तयः देव्या श्रीचक्रमध्यस्था रक्षां कुर्वन्तु सर्वदा। त्रैलोक्यमोहने चक्रे चतुरस्त्रशोभने पातु मामानिशं देवी त्रिपुरा परमेश्वरी। सर्वासा परिपूरके सर्वासा पूरके चक्रे सारे मनोहरे तत्र चक्रे नित्यं पातु मां त्रिपुरेश्वरी। तथा अष्टदलके चक्रे तु सर्वसंशोभकारके तत्र चक्रेश्वरी नित्यं पायात् त्रिपुरसुन्दरी। चतुर्दशारचक्रे तु शुभे सौभाग्यदायके तत्र चक्रेश्वरी नित्यं पायात् त्रिपुरवासिनी। सर्वार्थसाधके बाह्ये तथा चक्रराजके त्रिपुरा श्री सदा पातु मम कल्याणहेतवे। अन्तर्दशारचक्रे तु सर्वरक्षाकरे परे नित्यं चक्रेश्वरी देवी पाया त्रिपुरमालिनी। तथा अथाष्टकोणचक्रे तु सर्वरोगहरे परे पातु मां त्रिपुरा सिद्ध्या देवी चक्रेश्वरी सदा। सर्वसिद्धिप्रदे चक्रे गुणकोणे मनोहरे चक्रेश्वरी च मायनि रक्षां करोतु त्रिपुराम्बिका। सर्वानन्दमये चक्रे मध्ये बिन्दुसोमने महाचक्रेश्वरी पातु श्रीमत्त्रिपुरभैरवी। नित्या कामेश्वरी पातु पातु मां भगमालिनी। नित्यगृह्णा च मां पातु भेरुण्डा पातु सर्वदा। मां मन्निवासिनी पातु महावज्रेश्वरी तथा पातु मां शिवदूती च त्वरिता रक्षेत् सदा। कुलसुन्दरी मां पातु नित्या नित्य च पातु मां। नित्या नीलपताका च विजया पातु सर्वदा। श्रीसर्वमङ्गला पातु नित्या ज्वालांशुमालिनी। विचित्रा सर्वदा पातु षोडशी पातु सुन्दरी। षोडशी वसमा नित्या त्रिपञ्चतिगामिनी अनुलोम विलोमेन श्रीमत्त्रिपुरसुन्दरी। महाविद्या तुरीया तु पातु मां बहुरूपिणी। महासप्तशशी नित्या नित्यामानन्दरूपिणी। पूर्वं दक्षिणपश्चाच्च ऊर्ध्व उत्तरोर्ध्व अनुत्तमं बौद्धो वैदिकशैवाश्च सौरवैष्णव शाक्तकाः सृष्टिस्थितिलयाख्यानां वसो रक्षतु सर्वदा। अतस्रः स देव्यः जगिन्या पातु सर्वदा। चतुरस्रे महाचक्रे तारा मां परिरक्षतु। डाकिनी राकिनी पातु लाकिनी काकिनी तथा साकिनी हाकिनी पातु याकिनी सर्वरूपिणी। वर्णस्था मातृका सर्वा देहस्था मातृका सजः रक्षां कुर्वन्तु ताः सर्वा। चक्रराजे तु पूजिता श्रीचक्रपूजितायाः पूजिता जानपूजिताः सर्वास्ता पूजिता सन्तु श्रीमत्त्रिपुरसुन्दरी। चतुरस्रे महाचक्रे बुद्धो मां परिरक्षतु। पातु मामनिशं देवः सरोसारे प्रजापतिः। तथाष्टदलचक्रे तु शिवो मां परिरक्षतु। चतुर्दशारचक्रे तु भास्करो रक्षेत् सदा। द्विदशारे तथा पातु प्रभुर्नारायणो हरिः। अष्टारमध्यचक्रे तु मातु मां भुवनेश्वरी। अष्टारान्तस्त्रिकोणे तु आलिका पातु सर्वदा। त्रिकोणान्तरचक्रे तु पातु कात्यायनी च मां। नवचक्रेश्वरी नित्या जात्यावरमाकला पातु मामनिशं देवीं श्रीमत्त्रिपुरसुन्दरी। महात्रिपुरसुन्दर्या श्री चिन्तनीया जतः परा। ब्रह्मस्वरूपिणी पातु पञ्चब्रह्म परदेवता। पञ्चमी पातु सततं नित्यं रक्षतु सन्तमी। शान्तिं करोतु सा नित्यं नित्या पञ्चमी परदेवता। सा पुनः पञ्चमी शक्तिर्नित्या चैतन्यरूपिणी। कारणानन्दमध्यस्था पातु मां पञ्चमी सदा। पञ्चदत्तं सदा तथा पञ्च यत्किञ्चित् पञ्चमं श्रितं नित्यं पञ्चगुणैः पातु पञ्चमी परदेवता। पञ्चपञ्चाक्षरैर्मन्त्रैः पञ्चकूटैश्च पञ्चभिः पञ्चमी पातु सततं नित्यं रक्षतु पञ्चमी। श्रीविद्या तथा च तथा लक्ष्मीर्महाकाली। महालक्ष्मीस्तथैव च त्रिशक्तिः सर्वसाम्राज्यलक्ष्मीः पञ्चप्रकीर्तिताः श्रीविद्या च परञ्ज्योति परा निष्कलसाम्भवी अजपा मातृका चेति पञ्चकोशाः प्रकीर्तिताः श्रीविद्या त्वरिताश्चैव पारिजातेश्वरी तथा त्रिपुटा पञ्चबाणेशी पञ्चकल्पलता स्मृता श्रीविद्यामृतपीठेशी शूराशूरमितेश्वरी अन्नपूर्णेति विख्याता पञ्चकामधुगा स्मृताः श्रीविद्या शुद्धलक्ष्मीश्च मातङ्गी भुवनेश्वरी वाराही पञ्चरत्नामी ऐश्वर्यप्रकृतार्जिता गणेशोपकुटुकश्चैव क्षत्रिसुयोगिनी तदा तर्पिताबलिपात्रेण सर्वे रक्षन्तु पूजिताः। ऐशानां सर्वदा पातु नित्यं निर्मल्यवासिनी शेषिका सुन्दरी पातु बिन्दुचक्रनिवासिनी नित्यं कामकला पातु मुद्रां मां पातु खेचरी शक्तिमयीं सर्वदा पातु यामूलाधारवासिनी पातु काले मुद्रा मन्त्रोपधारस्तो सर्वस्ता सर्वदा सदा ताश्रीश्चते पूजिता सास्तु श्रीमत्त्रिपुरसुन्दरी श्रीमत्त्रिपुरसुन्दर्याः सवराजं मनोहरं पूजाक्रमेण कथितं साधकानां सुखवायं क्रमेणानेन विधिना श्रीमत्त्रिपुरसुन्दरीं सम्पूज्य साधको श्रेष्ठो रक्षामन्त्रं सदा स्मरेत् तदा पठयत्। प्रातःकाले शुचिर्भूत्वा निशां मायार्धरात्रिके अथवा सङ्कटे प्राप्ते राजस्थाने सुदुर्गमे जले वातस्थले वापि श्मशाने दुर्गमे गिरौ यत्र यत्र भये प्राप्ते स तथैव पठन् नरः सर्वावयभवामेन देवीं स्वचिन्त्य साधकः रक्षां कुर्वित यत्नेन सर्वा शुभविनाशिनीं। स्तोत्रं चाद्भुतमेवेदं त्रैलोक्योजापि दुर्लभं गोपनीयं प्रयत्नेन यादिच्छेत्मानुहीतितं तस्मै तस्मै दातव्यं वक्तव्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत्। भ्रष्टेभ्यो साधकेभ्योऽपि बान्धवेभ्यो न दर्शयेत्। दत्ते च सिद्धिहानिः साधित्याज्ञा शङ्करीकृता मन्त्राः पराङ्मुखा यान्ति क्रुद्धा भवति सुन्दरी। अशुभं च भवेत्तस्य तस्माद्यात्मेन गोपयेत्। यद्गृह्यते विद्याते स्तोत्रं ग्रन्थे लिखितमुत्तमं चञ्चलापि शिला भूत्वा कमला तत्र तिष्ठति। तस्माद्यत्वानि मां ग्रन्थं पूजयेत् गन्धपुष्पकैः पूजाफलं लभेन्नित्यं सुन्दरी सन्निभिर्भवेत्। तव राजमिमं पुण्यं ज पठेत् सुसमाहितः तत्फलं लभते तस्मात् श्रीनुध्वं साधकोत्तमः। वरमेकं योधीया सा पूजाफलमस्ते वेदिता मातृचक्रस्य साधको भुवि जायते। मासमेत क्रमेणैव पठेत् भक्तिपरायणः सर्गेऽपि विदितो भूत्वा देवी भक्तस्थलपुलतले भक्त्या च धारयेद्वस्तु लिखित्वा स्तोत्रमुत्तमा शिखायाम कथया कण्ठे बाहुबाभक्तिसंयुतः स्वभावे साधको श्रेष्ठो मातॄणां च सदा प्रियः लभते सर्वकामान् वै परं सस्त्वायनं भवेत्। तस्मादिदं प्रयत्नेन धारयेद्विधुना तथा पठित्वा पूजयित्वा च त्रैलोक्यं समानयेत्। भक्ता यदते तस्मै मन्त्रां रक्षकरं परां धृत्वा सौवर्णमध्यस्थां सर्वकामान् नरो लभेत्। यानि वञ्चति कामानि भक्तिमुक्तिकराणि च भवतेनात्र सन्देहः भूरि सर्वे रसातले दृष्ट्वा च साधकश्रेष्ठं गृहो राक्षसं हिंसकाः दूरादेव पलायन्ते च न सामर्थ्यश्च हिंसतुं विषां निर्विशतां जाति पापं निर्याति संसारं देवबाणमानवनो भूत्वा भूनुक्तु बहुलं सुखं तस्मान्नित्यं पठेद्विमान् मुक्तिकामार्थसिद्धये भक्त्या च धरेद्देवीं स्मराशां सर्वदा चरेत्। पूर्वजातिपरिज्ञानवेद्यं जन्मसहस्रकं त न पुनर्जायते न्यूनो मारणं नास्ति सा परं गन्धर्वरूपमान् भूत्वा सम्पूज्य परमेश्वरीं रक्षामन्त्रं पठित्वा च देवत्वं लभते ध्रुवम्। अपुत्रे लभते पुत्रं दरिद्रो लभते धनं यं यं वापि स्मरन् नित्यं तं तमाप्नोति निश्चितं। तति दुःखालये कष्टे भीमे निगडबन्धने सकृतपाठे कृते नित्यं निगूढान्मुच्यते ध्रुवं। दुष्कृतैर्भिचरैश्च रोगैर्यक्षादिभिस्ततः परप्रयुक्तैर्ग्रस्तोऽपि पठनान्मुच्यते नरः। एवं त्रिपुरसुन्दर्याः स्तवराजं मनोहरं रक्षामन्त्रं च सुवदं शिवेन प्रकृतिर्थितं यः पठेत् प्रयते भक्त्या सद्यो रोगात् समुच्यते। आयुरारोग्यमैश्वर्यं भुक्तिं मुक्तिं च विन्दति सर्वान् कामनो वाप्नोति देवेन्द्रस्यापि दुर्लभाम्। इत्युश्रीरुद्रजामले श्रीत्रिपुरास्तवराजः जगदम्बार्पणमस्तु।